श्री साईनाथ गुरुपूर्ण करुणामृत सागर विज्ञापनं मामकीनम् श्रोतव्यं भक्तवत्सल सदाचार सुगुणशील भवत्पादाब्जजुषां सताम् स्वयं मयि सदा भूयात् अनुग्रह परम्परा गुरुमार्ग प्रवर्धक दीनरक्षैक दीक्षित नियतं गुरुदासं माम् सुलभमार्ग सहायते ज्ञानभक्त्यादि सत्सम्प प्रदायिन्यानुकम्पया अकिञ्चनं मां वीक्षस्व मङ्गलं कुरु मे सदा। श्रीमद्वेङ्कटेश।